हरिः ॐ। श्रीबटुकभैरवस्तोत्रम् ध्यानम्। वन्दे बालं स्फटिकसदृशं कुन्तलोल्लासिवक्त्रं दिव्याकल्पैर्नवमणिमयैः किङ्किणीनूपुराढ्यैः दीप्ताकारं विशदवदनं सुप्रसन्नं त्रिनेत्रम् हस्ताब्जाभ्यां बटुकमनिशं शूलदण्डोदधानम्। ॐ भैरवो भूतनाथश्च भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालश्च क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसासी खरपराशी स्मरान्तकृत् रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालः शमनः कलाकाष्ठा तनुः कविः त्रिनेत्रो बहुनेत्रश्च तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभागवान् नागहारो नागकेशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिनेत्रो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकभृत् त्रिवित्ततनयो डिम्भः शान्तः शान्तजनप्रियः बटुको बटुवेशश्च खट्वाङ्गवरधारकः भूताध्यक्षः पशुपतिर्भिक्षुकः परिचारकः धूर्तो दिगम्बरः शौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिर्निधीशश्च ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः सखीसखः भूधरो भूधराधीशो भूपतिर्भूतरात्मजः कपालधारी मुण्डी च नागयज्ञोपवीतिवान् जृम्भणो मोहनस्तम्भी मारणः क्षोभणस्तथा शुद्धनीलञ्जनप्रख्य देहमुण्डविभूषणः बलिभुग्बलिभुग्नाथो बालो बालपराक्रम सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिः कान्तः कामिनी वष्कृद्विषी जगद्रक्षाकरोऽनन्तो मायामन्त्रोषधीमयः सर्वसिद्धिप्रदो वैद्यः प्रभविष्णुरितीवहि फलश्रुतिः अष्टोत्तरशतं नाम्ना भैरवस्य महात्मनः मया ते कथितं देवी रहस्य सर्वकामदं य इदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चित् न च भूतभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित् पातकेभ्यो भयं नैव पठेत् स्तोत्रमतः शुधिः मारीभये राजभये तथा चोराग्रजे भये औत्पातिके भये चैव तथा धूस्वप्नजे भये बन्धने च महाघोरे पठेत् स्तोत्रमनन्यधीः सर्वप्रशममायाति भयं भैरवकीर्तनात् आवाहनं न जानामि विसर्जनं पूजाकर्म न जानामि क्षमस्व परमेश्वर मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वर मया यत्पूजितं देव परिपूर्णं तदस्तु मे इति श्रीबटुकभैरवस्तोत्रं सम्पूर्णम्।